श्री गणेशाय नमः। अथ श्री पुरुषोत्तम सहस्रनाम स्तोत्र। पुराण पुरुषो विष्णुः पुरुषोत्तम उच्यते। नाम्नां सहस्रं वक्ष्यामि तस्य भागवतोद्धृतां। यस्य प्रसादाद् वागीशः प्रजेशा विभवोन्नताः। क्षुद्रा अपि भवन्त्याशु श्रीकृष्णं तं नतोऽस्म्यहम्। अनन्ता एव कृष्णस्य लीलानां प्रवर्तिकाः। उक्ता भागवते गुहाः प्रकटा अपि कुत्रचित्। अतस्तानि प्रवक्ष्यामि नामानि मुरवैरिणः। सहस्रं यस्तु पठितैः पठितं स्याच्छुकामृतम्। कृष्णनाम सहस्रस्य ऋषिरग्निर्निरूपितः। गायत्री च तथा छन्दो देवता पुरुषोत्तमः। विनियोगः समस्तेस्तु पुरुषार्थेषु वै मतः। बीजं भक्तप्रियः शक्तिः सत्यवागुच्यते हरिः। भक्तोद्धरणयत्नस्तु मन्त्रोऽत्र परमो मतः। अवतारित भक्तांशः कीलकं परिकीर्तितम्। अस्त्रं सर्वसमर्थश्च गोविन्दः कवचं मतम्। पुरुषो ध्यानमन्त्रोक्तः सिद्धिः शरणसंस्मृतिः। श्रीकृष्णः सच्चिदानन्दो नित्यलीला विनोदकृत्। सर्वागमविनोदी च लक्ष्मीशः पुरुषोत्तमः। आदिकालः सर्वकालः कालात्मा माययावृतः। भक्तोद्धारप्रयत्नात्मा जगत्कर्ता जगन्मयः। नामलीलापरो विष्णुर्व्यासात्मा शुकमोक्षदः। व्यापी वैकुण्ठदाता च श्रीमद्भागवतागमः। शुकवागमृताब्धीन्दुः शौनकाद्यखिलेष्टदः। भक्तिप्रवर्तकस्ताता व्यासचिन्ताविनाशकः। सर्वसिद्धान्तवागात्मा नारदाद्यखिलेष्टदः। अन्तरात्मा ध्यानगम्यो भक्तिरत्नप्रदायकः। मुक्तोपसृप्यः पूर्णात्मा मुक्तानां रतिवर्धनः। भक्तकार्यैकनिरतो द्रोण्यस्त्रविनिवारकः। भक्तस्मयप्रणेता च भक्तवाक्परिपालकः। ब्रह्मण्यदेवो धर्मात्मा भक्तानां च परीक्षकः। आसन्नहितकर्ता च मायाहितकरः प्रभुः। उत्तराप्राणदाता च ब्रह्मास्त्रविनिवारकः। सर्वतः पाणवपतिः परीक्षिच्छुद्धिकारणम्। गुहात्मा सर्ववेदेषु भक्तैकहृदयङ्गमः। कुन्तीस्तुत्यः प्रसन्नात्मा परमाद्भुतकार्यकृत्। भीष्ममुक्तिप्रदः स्वामी भक्तमोहनिवारकः। सर्वावस्थासु संसेव्यः समः सुखहितप्रदः। कृतकृत्यः सर्वसाक्षी भक्तस्त्रीरतिवर्धनः। सर्वसौभाग्यनिलयः परमाश्चर्यरूपधृक्। अनन्तपुरुषस्वामी द्वारकाभाग्यभाजनम्। बीजसंस्कारकर्ता च परीक्षिज्जानपोषकः। सर्वत्र पूर्णगुणकः सर्वभूषणभूषितः। सर्वलक्षणदाता च धृतराष्ट्रविमुक्तिदः। सन्मार्गरक्षको नित्यं विदुरप्रीतिपूरकः। लीलाव्यामोहकर्ता च कालधर्मप्रवर्तकः। पाणवानां मोक्षदाता परीक्षितभाग्यवर्धनः। कलिनिग्रहकर्ता च धर्मादीनां च पोषकः। सत्सङ्गजानहेतुश्च श्रीभागवतकारणम्। प्राकृतादृष्टमार्गश्च श्रोतव्यः सकलागमैः। कीर्तितव्यः शुद्धभावैः स्मर्तव्यश्चात्मवित्तमैः। अनेकमार्गकर्ता च नानाविधगतिप्रदः। पुरुषः सकलाधारः सत्त्वैकनिलयात्मभुः। सर्वधेयो योगगम्यो भक्त्या ग्राह्यः सुरप्रियः। जन्मादिसार्थककृतिर्लीलाकर्ता पतिः सताम्। आदिकर्ता तत्त्वकर्ता सर्वकर्ता विशारदः। नानावतारकर्ता च ब्रह्माविर्भावकारणम्।
दशलीला विनोदी च नानासृष्टिप्रवर्तकः अनेककल्पकर्ता च सर्वदोषविवर्जितः वैराग्यहेतुस्तीर्थात्मा सर्वतीर्थफलप्रदः तीर्थशुद्धैकनिलयः स्वमार्गपरिपोषकः तीर्थकीर्तिर्भक्तगम्यो भक्तानुशयकार्यकृत् भक्ततुल्यः सर्वतुल्यः स्वेच्छा सर्वप्रवर्तकः गुणातीतो नवद्यात्मा सर्गलीलाप्रवर्तकः साक्षात् सर्वजगत्कर्ता महदादिप्रवर्तकः मायाप्रवर्तकः साक्षी मायारतिविवर्धनः आकाशात्मा चतुर्मूर्तिश्चतुर्धा भूतभावनः रजः प्रवर्तको ब्रह्मा मरीच्यादिपितामहः वेदकर्ता यज्ञकर्ता सर्वकर्तामितात्मकः अनेकसृष्टिकर्ता च दशधा सृष्टिकारकः यज्ञाङ्गो यज्ञवाराहो भूधरो भूमिपालकः सेतुरविधरणो चैत्रो हिरण्याक्षान्तकः सुरः दितिकश्यपकामैक हेतुसृष्टिप्रवर्तकः देवाभयप्रदाता च वैकुण्ठाधिपतिर्महान् सर्वगर्वप्रहारी च शनकाद्यखिलार्थदः सर्वाश्वासनकर्ता च भक्ततुल्याहवप्रदः काललक्षणहेतुश्च सर्वार्थज्ञापकः परः भक्तोन्नतिकरः सर्व प्रकारसुखदायकः नानायुद्धप्रहरणो ब्रह्मशापविमोचकः पुष्टिसर्गप्रणेता च गुणसृष्टिप्रवर्तकः कर्दमेष्टप्रदाता च देवहूत्यखिलार्थदः शुक्लनारायणः सत्य कालधर्मप्रवर्तकः ज्ञानावतारः शान्तात्मा कपिलः कालनाशकः त्रिगुणाधिपतिः साङ्ख्य शास्त्रकर्ता विशारदः सर्गदूषणहारी च पुष्टिमोक्षप्रवर्तकः लौकिकानन्ददाता च ब्रह्मानन्दप्रवर्तकः भक्तिसिद्धान्तवक्ता च सगुणज्ञानदीपकः आत्मप्रदः पूर्णकामो योगात्मा योगभावितः जीवनमुक्तिप्रदः श्रीमानन्यभक्तिप्रवर्तकः कालसामर्थ्यदाता च कालदोषनिवारकः गर्भोत्तमज्ञानदाता कर्ममार्गनियामकः सर्वमार्गनिराकर्ता भक्तिमार्गैकपोषकः सिद्धिहेतुः सर्वहेतुः सर्वाश्चर्यैककारणं चेतनाचेतनपतिः समुद्रपरिपूजितः साङ्ख्याचार्यस्तुतः सिद्धः पूजितः सर्वपूजितः विसर्गकर्ता सर्वेशः कोटिसूर्यसमप्रभः अनन्तगुणगम्भीरो महापुरुषपूजितः अनन्तसुखदाता च ब्रह्मकोटिप्रजापतिः सुधाकोटिस्वास्थ्यहेतुः कामधुक्कोटिकामदः समुद्रकोटिगम्भीरस्तीर्थकोटिसमाह्वयः सुमेरुकोटिनिष्कम्पः कोटिब्रह्माण्डविग्रहः कोट्यश्वमेधपापघ्नो वायुकोटिमहाबलः कोटीन्दुजगदानन्दी शिवकोटिप्रसादकृत् सर्वसद्गुणमाहात्म्यः सर्वसद्गुणभाजनं मनवादिप्रेरको धर्मो यज्ञनारायणः परः आकूतिसूनुर्देवेन्द्रो रुचिजन्माभयप्रदः दक्षिणापतिरोजस्वी क्रियाशक्तिः परायणः दत्तात्रेयो योगपतिर्योगमार्गप्रवर्तकः अनसूयागर्भरत्नं ऋषिवंशविवर्धनः गुणत्रयविभागश्च चतुर्वर्गविशारदः नारायणो धर्मसूनुर्मूर्तिपुण्ययशस्करः सहस्रकवचच्छेदी तपः सारूनरप्रियः विश्वानन्दप्रदः कर्म साक्षी भारतपूजितः अनन्ताद्भुतमाहात्म्यो
बदरी स्थान भूषणम जित कामो जित क्रोधो जित संगो जितेन्द्रियः उर्वशी प्रभवः स्वर्ग सुखदायी स्थिति प्रदः अमानी मानदो गोप्ता भगवच्छास्त्र बोधकः ब्रह्मादिवन्द्यो हंसप्सृ माया वैभव कारणम विविधानंत सर्गात्मा विश्वपूरण तत्परः यज्ञ जीवन हेतुश्च यज्ञ स्वामीष्टबोधकः नाना सिद्धांत गम्यश्च सप्ततंतुश्च षड्गुणः प्रतिसर्ग जगत्कर्ता नाना लीला विशारदः ध्रुव प्रियो ध्रुव स्वामी चिंतिताधिकदायकः दुर्लभानंत फलदो दयानिधिरमित्रः अंगस्वामी कृपासारो वैन्यो भूमि नियामकः भूमिदोग्धा प्रजा प्राण पालनैकपरायणः यशोदाता ज्ञानदाता सर्वधर्म प्रदर्शकः पुरंजनो जगन्मित्रं विसर्गान्त प्रदर्शकः प्रचेत सांपतिश्चित्र भक्ति हेतुर्जनार्दनः स्मृति हेतु ब्रह्म भाव सायुज्यादि प्रदः शुभः विजयी स्थिति लीलाब्धि अच्युतो विजय प्रदः स्वसामर्थ्य प्रदो भक्त कीर्ति हेतुरधोक्षजः प्रियव्रत प्रिय स्वामी स्वेच्छावाद विशारदः संज्ञगम्यः स्वप्रकाशः सर्वसंग विवर्जितः इच्छायां च समर्यादस् त्यागमात्रोपलम्भनः अचिन्त्य कार्यकर्ता च तर्कागोचर कार्यकृत् श्रृंगार रस मर्यादा आग्निध्र रस भाजनम नाभीष्टपूरकः कर्म मर्यादा दर्शनोत्सुकः सर्वरूपोद्भुततमो मर्यादा पुरुषोत्तमः सर्वरूपेषु सत्यात्मा कालसाक्षी शशिप्रभः मेरुदेवी व्रतफल मृषभो भगलक्षणः जगत्संतर्पको मेघ रूपी देवेन्द्रदर्पः जयन्ती पतिरत्यन्त प्रमाणाशेषलौकिकः शतधान्यस्तभूतात्मा शतानन्दो गुणप्रसूः वैष्णवोत्पादनपरः सर्वधर्मोपदेशकः परहंस क्रियागोप्ता योगचर्या प्रदर्शकः चतुर्थाश्रम निर्णेता सदानंद शरीरवान प्रदर्शितान्यधर्मश्च भरत स्वाम्य पारकृत यथावत् कर्म कर्ता च संगानिष्ठ प्रदर्शकः आवश्यक पुनर्जन्म कर्म मार्ग प्रदर्शकः यज्ञ रूप मृगः शान्तः सहिष्णुः सत्पराक्रमः रहुगण गतिज्ञश्च रहुगण विमोचकः भवाटवी तत्ववक्ता बहिर्मुख हिते रतः गयस्वामी स्थानवंश कर्ता स्थान विभेदकृत पुरुषावयवो भूमि विशेष विनिरूपकः जम्बुद्वीपपतिर्मेरु नाभिपद्मरुहाश्रयः नाना विभूति लीलाढ्यो गंगोत्पत्ति निदानकृत गंगा माहात्म्य हेतुश्च गंगा रूपोति गूढ़कृत वैकुंठ देह हेत्वंबु जन्मकृत सर्व पावनः शिवस्वामी शिवोपास्यो गूढ़ः संकर्षणात्मकः स्थान रक्षार्थ मत्स्यादि रूपः सर्वैकपूजितः उपास्य नाना रूपात्मा ज्योतिरूपो गतिप्रदः सूर्यनारायणो वेद कान्तिरुज्ज्वलवेशधृक् हंसोऽन्तरिक्षगमनः सर्वप्रसवकारणम् आनन्दकर्ता वसुदो बुधो वाक्पतिरुज्ज्वलः कालात्मा कालकालश्च कालच्छेदकृदुत्तमः शिशुमारः सर्वमूर्ति राधिदैविकरूपधृक् अनन्तसुखभोगाढ्यो विवरैश्वर्यभाजनम् शङ्कर्षणो दैत्यपतिः सर्वाधारो बृहद्वपुः अनन्तनरकच्छेदी स्मृतिमात्रार्तिनाशनः सर्वानुग्रहकर्ता च मर्यादाभिन्नशास्त्रकृत् कालान्तकभयच्छेदी नाम सामर्थ्यरूपधृक् उद्धारा नरः गोप्त्रात्मा
नामादिप्रेरकोत्तमः अजामिलमहादुष्ट मोचको घविमोचकः धर्मवक्ता क्लिष्टवक्ता विष्णुधर्मस्वरूपधृक् सन्मार्गप्रेरको धर्ता त्यागहेतुरधोक्षजः वैकुण्ठपुरनेता च दाससंवृद्धिकारकः दक्षप्रसादकृद्धंस गुह्यस्तुतिविभावनः स्वाभिप्रायप्रवक्ता च मुक्तजीवप्रसूतिकृत् नारदप्रेरणात्मा च हर्यश्वब्रह्मभावनः सबलाश्वहितो गूढ वाक्यार्थज्ञापनक्षमः गूढार्थज्ञापनः सर्व मोक्षानन्दप्रतिष्ठितः पुष्टिप्ररोहहेतुश्च दाशैकज्ञातहृद्गतः शान्तिकर्ता सुहितकृत् स्त्रीप्रसूः सर्वकामधुक् पुष्टिवंशप्रणेता च विश्वरूपेष्टदेवता कवचात्मा पालनात्मा वरमोपचितिकारणम् विश्वरूपशिरच्छेदी त्वाष्ट्रयज्ञविनाशकः वृत्रस्वामी वृत्रगम्यो वृत्रव्रतपरायणः वृत्रकीर्तिवृत्रमोक्षो मघवत्प्राणरक्षकः अश्वमेधहविरभोक्ता देवेन्द्रामीवनाशकः संसारमोचकश्चित्र केतुबोधनतत्परः मन्त्रसिद्धिः सिद्धिहेतुः सुसिद्धिफलदायकः महादेवतिरस्कर्ता भक्त्यै पूर्वार्थनाशकः देवब्राह्मणविद्वेष वैमुख्यज्ञापकः शिवः आदित्यो दैत्यराजश्च महत्पतिरचिन्त्यकृत् मरुताम्भेदकस्त्राता व्रतात्मा पुंप्रसूतिकृत् कर्मात्मा वासनात्मा च ऊतिलीलापरायणः समदैत्यसुरः स्वात्मा वैषम्यज्ञानसंश्रयः देहाद्युपाधिरहितः सर्वज्ञः सर्वहेतुवित् ब्रह्मवाक्स्थापनपरः स्वजन्मावधिकार्यकृत् सद्सद्वासनाहेतुस्त्रिसत्यो भक्तमोचकः हिरण्यकशिपुद्वेषी प्रविष्टात्मातिभीषणः शान्तिज्ञानादिहेतुश्च प्रह्लादोत्पत्तिकारणम् दैत्यसिद्धान्तसद्वक्ता तपःसार उदारधिः दैत्यहेतुप्रकटनो भक्तिचिह्नप्रकाशकः सद्वेषहेतुः सद्वेष वासनात्मा निरन्तरः नैष्ठुर्यसीमा प्रह्लाद वत्सलः सङ्गदोषः महानुभावः साकारः सर्वाकारः प्रमाणभूः स्तम्भप्रसूतिर्नृहरिर्नृसिंहो भीमविक्रमः विकटास्यो ललज्जिह्वो नखशस्त्रो जवोत्कटः हिरण्यकशिपुच्छेदी क्रूरदैत्यनिवारकः सिंहासनस्थः क्रोधात्मा लक्ष्मीभयविवर्धनः ब्रह्माद्यत्यन्तभयभूर्पूर्वाचिन्त्यरूपधृक् भक्तैकशान्तहृदयो भक्तस्तुत्यः स्तुतिप्रियः भक्ताङ्गलेहनोद्धूत क्रोधपुञ्जः प्रशान्तधिः स्मृतिमात्रभयत्राता ब्रह्मबुद्धिप्रदायकः गोरूपधार्यमृतपाः शिवकीर्तिविवर्धनः धर्मात्मा सर्वकर्मात्मा विशेषात्मा श्रमप्रभुः संसारमग्नशोद्धर्ता सन्मार्गाखिलतत्त्ववाक् आचारात्मा सदाचारः मनवन्तरविभावनः स्मृत्याशेषा शुभहरो गजेन्द्रस्मृतिकारणम् जातिस्मरणहेत्वैक पूजाभक्तिस्वरूपदः यज्ञोभयान्मनुत्राता विभुरब्रह्मव्रताश्रयः सत्यसेनो दुष्टघाती हरिर्गजविमोचकः वैकुण्ठो लोककर्ता च अजितोऽमृतकारणम् उरुक्रमो भूमिहर्ता सार्वभौमो बलिप्रियः विभुः सर्वहितैकात्मा विश्वक्सेनः शिवप्रियः धर्मसेतुर्लोकधृतिः सुधामान्तरपालकः उपहर्ता योगपतिर्बृहद्भानुः क्रियापतिः चतुर्दश प्रमाणात्मा धर्मो मन्वादिबोधकः लक्ष्मीभोगैकनिलयो देवमन्त्रप्रदायकः दैत्यव्यामोहकः साक्षात् गरुडस्कन्धसंश्रयः
लीलामन्दरधारी च दैत्यवासुकी पूजितः समुद्रोन्मथनायत्तो विघ्नकर्ता स्ववाक्यकृत् आदिकूर्मः पवित्रात्मा मन्दराघर्षणोत्सुकः श्वासैर्जदब्धिवार्वीचिः कल्पान्तावधिकार्यकृत् चतुर्दश महारत्नो लक्ष्मी सौभाग्यवर्धनः धन्वन्तरिः सुधाहस्तो यज्ञभोक्तार्तिनाशनः आयुर्वेदप्रणीता च देवदैत्याखिलार्चितः बुद्धिव्यामोहको देव कार्यसाधनतत्परः स्त्रीरूपो मायया वक्ता दैत्यान्तःकरणप्रियः पायितामृतदेवांशो युद्धहेतुस्मृतिप्रदः सुमालिमालिवधकृन् माल्यवत्प्राणहारकः कालनेमिशिरच्छेदि दैत्ययज्ञविनाशकः इन्द्रसामर्थ्यदाता च दैत्यशेषस्थितिप्रियः शिवव्यामोहको मायि भृगुमन्त्रस्वशक्तिदः बलिजीवनकर्ता च स्वर्गहेतुर्व्रतार्चितः आदित्यानन्दकर्ता च कश्यपादितिसम्भवः उपेन्द्र इन्द्रावरजो वामन ब्रह्मरूपधृक् ब्रह्मादिसेवितवपुर् यज्ञपावन तत्परः याञ्चोपदेशकर्ता च ज्ञापिता शेषसंस्थितिः सत्यार्थप्रेरकः सर्व हर्ता गर्वविनाशकः त्रिविक्रमस्त्रिलोकात्मा विश्वमूर्तिः पृथुस्रवाः पाशबद्धबलिः सर्व दैत्यपक्षोपमर्दकः श्रुतलस्थापितबलिः स्वर्गाधिकसुखप्रदः कर्मसम्पूर्तिकर्ता च स्वर्गसंस्थापितामरः ज्ञातत्रिविधधर्मात्मा महामीनोऽब्धिसंश्रयः सत्यव्रतप्रियो गोप्ता मत्स्यमूर्तिधृतश्रुतिः शृङ्गबद्धधृतक्षोणिः सर्वार्थज्ञापको गुरुः ईशसेवकलीलात्मा सूर्यवंशप्रवर्तकः सोमवंशोद्भवकरो मनुपुत्रगतिप्रदः अम्बरीशप्रियः साधुर्दुर्वासो गर्वनाशकः ब्रह्मशापोपसंहर्ता भक्तकीर्तिविवर्धनः इक्ष्वाकुवंशजनकः सगराद्यखिलार्थदः भगीरथमहायत्नो गङ्गाधौताङ्घ्रिपङ्कजः ब्रह्मस्वामी शिवस्वामी सगरात्मजमुक्तिदः खड्वाङ्गमोक्षहेतुश्च रघुवंशविवर्धनः रघुनाथो रामचन्द्रो रामभद्रो रघुप्रियः अनन्तकीर्तिः पुण्यात्मा पुण्यश्लोकैकभास्करः कौशलेन्द्रः प्रमाणात्मा सेव्यो दशरथात्मजः लक्ष्मणो भरतश्चैव शत्रुघ्नो व्यूहविग्रहः विश्वामित्रप्रियो दान्तस्ताडकावधमोक्षदः वायव्यास्त्राब्धिनिक्षिप्त मारीचश्च सुबाहुः वृषध्वजधनुर्भङ्ग प्राप्तसीतामहोत्सवः सीतापतिर्भृगुपति गर्वपर्वतनाशकः अयोध्यास्थमहाभोग युक्तलक्ष्मीविनोदवान् कैकेयीवाक्यकर्ता च पितृवाक्परिपालकः वैराग्यबोधको नश्य सात्विकस्थानबोधकः अहल्यादुःखहारी च गुहस्वामी स लक्ष्मणः चित्रकूटप्रियस्थानो दण्डकारण्यपावनः शरभङ्गसुतीक्ष्णादि पूजितोऽगस्त्यभाग्यभुः ऋषिसम्प्रार्थितकृतिर्विराधवधपण्डितः छिन्नशूर्पणखानाशः खरदूषणघातकः एकबाणहतानेक सहस्रबलराक्षसः मारीचघाती नियत सीतासम्बन्धशोभितः सीतावियोगनाट्यश्च जटायुर्वधमोक्षदः शबरीपूजितो भक्त हनुमत्प्रमुखावृतः दुन्दुभ्यस्थिप्रहरणः सप्ततालविभेदनः सुग्रीवराज्यदो वाली घाती सागरशोषणः
सेतुबन्धनकर्ता च विभीषणहितप्रदः रावणादिशिरच्छेदी राक्षसाघौघनाशकः सीताभयप्रदाता च पुष्पकागमनोत्सुकः अयोध्यापतिरत्यन्त सर्वलोकसुखप्रदः मथुरापुरनिर्माता सुकृतज्ञस्वरूपदः जनकज्ञानगम्यश्च ऐलान्तप्रकटश्रुतिः हैहयान्तकरो रामो दुष्टक्षत्रविनाशकः सोमवंशहितैकात्मा यदुवंशविवर्धनः परब्रह्मवतरणः केशवः क्लेशनाशनः भूमिभारावतरणो भक्तार्थाखिलमानसः सर्वभक्तनिरोधात्मा लीलानन्तनिरोधकृत् भूमिष्ठपरमानन्दो देवकीशुद्धिकारणम् वसुदेवज्ञाननिष्ठ समजीवनिवारकः सर्ववैराग्यकरण स्वलीलाधारशोधकः मायाज्ञापनकर्ता च शेषसंहारसंहृतिः भक्तक्लेशपरिज्ञाता तन्निवारणतत्परः आविष्टवसुदेवांशो देवकीगर्भभूषणं पूर्णतेजोमयः पूर्णः कंसाधृश्यप्रतापवान् विवेकज्ञानदाता च ब्रह्माद्यखिलसंस्तुतः सत्यो जगत्कल्पतरुर्नानारूपविमोहनः भक्तिमार्गप्रतिष्ठाता विद्वन्मोहप्रवर्तकः मूलकालगुणद्रष्टा नयनानन्दभाजनं वसुदेवसुखाब्धिश्च देवकीनयनामृतं पितृमातृस्तुतः पूर्व सर्ववृत्तान्तबोधकः गोकुलागतिलीलाप्त वसुदेवकरस्थितिः सर्वेशत्वप्रकटनो मायाव्यत्ययकारकः ज्ञानमोहितदुष्टेशः प्रपञ्चास्मृतिकारणं यशोदानन्दनो नन्द भाग्यभूगोकुलोत्सवः नन्दप्रियो नन्दसूनुर्यशोदायाः स्तनन्धयः पूतनाशुपयः पाता मुग्धभावातिसुन्दरः सुन्दरी हृदयानन्दो गोपीमन्त्राभिमन्त्रितः गोपालाश्चर्यरसकृत् शकटासुरखण्डनः नन्दव्रजजनानन्दी नन्दभाग्यमहोदयः तृणावर्तवधोत्साहो यशोदाज्ञानविग्रहः बलभद्रप्रियः कृष्णः शङ्कर्षणसहायवान् रामानुजो वासुदेवो गोष्ठाङ्गणगतिप्रियः किङ्किणीरवभावज्ञो वत्सपुच्छावलम्बनः नवनीतप्रियो गोपी मोहसंसारनाशकः गोपबालकभावज्ञश्चौर्यविद्याविशारदः मृत्स्नाभक्षणलीलास्य माहात्म्यज्ञानदायकः धराद्रोणप्रीतिकर्ता दधिभाण्डविभेदनः दामोदरो भक्तवश्यो यमलार्जुनभञ्जनः बृहद्वनमहाश्चर्यो वृन्दावनगतिप्रियः वत्सघाती बालकेलिर्बकासुरनिषूदनः अरण्यभोक्ताप्यथवा बाललीलापरायणः प्रोत्साहजनकश्चैव मघासुरनिषूदनः व्यालमोक्षप्रदः पुष्टो ब्रह्ममोहप्रवर्धनः अनन्तमूर्तिः सर्वात्मा जङ्गमस्थावराकृतिः ब्रह्ममोहनकर्ता च स्तुत्य आत्मा सदा प्रियः पौगण्डलीलाभिरतिर्गोचारणपरायणः वृन्दावनलतागुल्म वृक्षरूपनिरूपकः नादब्रह्मप्रकटनो वयः प्रतिकृतिस्वनः बर्हिनृत्यानुकरणो गोपालानुकृतिस्वनः सदाचारप्रतिष्ठाता बलश्रमनिराकृतिः तरुमूलकृताशेष तल्पशायीसखिस्तुतः गोपालसेवितपदः श्रीलालितपदाम्बुजः गोपसम्प्रार्थितफल दाननाशितधेनुकः कालीयफणिमाणिक्य रञ्जितश्रीपदाम्बुजः दृष्टिसञ्जीविताशेष गोपिकाप्रियः लीलासम्पीतदावाग्निः प्रलम्बवधपण्डितः दावाग्न्यावृतगोपाल दृष्ट्याच्छादनवह्निपः
वर्षा शरद विभूति श्रीर गोपी काम प्रबोधकः गोपीरत्नस्तुताशेष वेणुवाद्य विशारदः कात्यायनी व्रतव्याज सर्वभावाश्रिताङ्गनः सत्संगतिस्तुतिव्याज स्तुतवृन्दावनाङ्घ्रिपः गोपच्छुच्छान्ति संव्याज विप्रभार्या प्रसादकृत् हेतुप्राप्तेन्द्रियागस्व कार्यगोषवबोधकः शैलरूपकृताशेष रसभोगसुखावहः लीलागोवर्धनोद्धार पालित स्वव्रजप्रियः गोपस्वच्छन्दलीलार्थ गर्गवाक्यार्थबोधकः इन्द्रधेनुस्तुतिप्राप्त गोविन्देन्द्राभिधानवान् व्रतादिधर्मसंशक्त नन्दक्लेशविनाशकः नन्दादिगोपमातृष्ट वैकुण्ठगतिदायकः वेणुवादस्मरक्षोभ मत्तगोपी विमुक्तिदः सर्वभावप्राप्तगोपी सुखसंवर्धनक्षमः गोपी गर्वप्रणाशार्थ तिरोधानसुखप्रदः कृष्णभावव्याप्तविश्व गोपी भावितवेषधृक् राधाविशेषसंभोग प्राप्तदोषनिवारकः परमप्रीतिसङ्गीत सर्वाद्भुतमहागुणः मानापनोदनाक्रन्द गोपीदृष्टिमहोत्सवः गोपिकाव्याप्तसर्वाङ्गः स्त्रीसम्भाषाविशारदः रासोत्सवमहासौख्य गोपीसम्भोगसागरः जलस्थलरतिव्याप्त गोपीदृष्ट्यभिपूजितः शास्त्रानपेक्षकामैक मुक्तिद्वारविवर्धनः सुदर्शनमहासर्प ग्रस्तनन्दविमोचकः गीतमोहितगोपीध्री शङ्खचूर्णविनाशकः गुणसङ्गीतसन्तुष्टिर्गोपीसंसारविस्मृतिः अरिष्टमथनो दैत्य बुद्धिव्यामोहकारकः केशिघाती नारदेष्टो व्योमासुरविनाशकः अक्रूरभक्तिसम्राद्ध पादरेणुमहानिधिः रथावरोह शुद्धात्मा गोपीमानसहारकः हृदसन्दर्शिताशेष वैकुण्ठाक्रूरसंस्तुतः मथुरागमनोत्साहो मथुराभाग्यभाजनं मथुरानगरी शोभा दर्शनोत्सुकमानसः दुष्टरञ्जकघाती च वायकार्चितविग्रहः वस्त्रमाला सुशोभाङ्गः कुब्जालेपनभूषितः कुब्जाशुरूपकर्ता च कुब्जारतिवरप्रदः प्रसादरूपसन्तुष्ट हरकोदण्डखण्डनः शकलाहतकंशाप्त धनुरक्षकसैनिकः जाग्रत्स्वप्नभयव्याप्त मृत्युलक्षणबोधकः मथुरामल ओजस्वी मल्लयुद्धविशारदः सद्यः कुवलयापीड घाती चाणूरमर्दनः लीलाहत महामल्लः शलतोषलघातकः कंसातकोजितामित्रो वसुदेवविमोचकः ज्ञाततत्त्वपितृज्ञान मोहनामृतवाङ्मयः उग्रसेन प्रतिष्ठाता यादवाधिविनाशकः नन्दादिसान्त्वनकरो ब्रह्मचर्यव्रते स्थितः गुरुशुश्रूषणपरो विद्यापारमितेश्वरः सान्दीपनिमृतापत्य दाता कालान्तकादिजित् गोकुलाश्वासनपरो यशोदानन्दपोषकः गोपिकाविरहव्याज मनोगतिरतिप्रदः समोद्धवभ्रमर्वाक गोपिकामोहनाशकः कुब्जारतिप्रदो क्रूर पवित्रीकृतभूगृहः पृथादुःखप्रणेता च पाण्डवानां सुखप्रदः जरासन्धसमानीत सैन्यघाती विचारकः यवनव्याप्तमथुरा जनदत्तकुशस्थलिः द्वारकाद्भुतनिर्माण विस्मापितसुरासुरः मनुष्यमात्रभोगार्थ भूम्यानीतेन्द्रवैभवः
यवन व्याप्त मथुरा निर्गमानंद विग्रह मुचुकुंद महाबोध यवन प्राण दर्पः मुचुकुंदस्तुताशेष गुणकर्म महोदय फल प्रदान संतुष्टिर जन्मांतरित मोक्षदः शिव ब्राह्मण वाक्याप्त जय भीति विभावनः प्रवर्षण प्रार्थिताग्नि दान पुण्य महोत्सवः रुक्मिणी रमणः काम पिता प्रद्युम्न भावनः श्यमंतक मणिव्याज प्राप्त जाम्बवती पतिः सत्यभामा प्राणपतिः कालिंदी रतिवर्धनः मित्रविंदापतिः सत्या पतिर्वृषनिषूदनः भद्रावांछित भरता च लक्ष्मणावरणक्षमः इंद्रादि प्रार्थित वध नरकासुरसूदनः मुरारिः पीठहन्ता च ताम्रादि प्राणहारकः षोडश स्त्री सहस्रेशः छत्रकुण्डलदानकृत् पारिजातापहरणो देवेन्द्र मदनाशकः रुक्मिणी समसर्वस्त्री साध्यभोगरतिप्रदः रुक्मिणी परिहासोक्ति वाक्तिरोधानकारकः पुत्र पौत्र महाभाग्य गृहधर्म प्रवर्तकः शंबरांतक सत्पुत्र विवाह हत रुक्मिकः उषापहृत पौत्र श्री बाणबाहु निवारकः शीत ज्वर भय व्याप्त ज्वर संस्तुत षड्गुणः शंकर प्रतियोद्धा च द्वंद्व युद्ध विशारदः नृगपाप प्रभित्ता च ब्रह्म स्वगुण दोषदृक् विष्णु भक्ति विरोधैक ब्रह्म स्वविनिवारकः बलभद्राहित गुणो गोकुल प्रीतिदायकः गोपी स्नेहैक निलयो गोपी प्राण स्थिति प्रदः वाक्यातिगामीय यमुना हलाकर्षण वैभवः पौंड्रकत्याजित स्पर्ध काशीराज विभेदनः काशी निदाह करणः शिवभस्म प्रदायकः द्विविध प्राणघाती च कौरवाखर्वगर्वनुत् लांगला कृष्ण नगरी संविघ्नाखिल नागरः प्रपन्नाभयदः सांब प्राप्त सन्मान भाजनम नारदान्विष्ट चरणो भक्त विक्षेपनाशकः सदाचारैक निलयः सुधर्माध्यासितासनः जरासन्धावरुद्धेन विज्ञापित निजक्लमः मंत्रुध्यवादि वाक्योक्त प्रकारैकपरायणः राजसूयादि मखकृत संप्रार्थित सहायकृत इंद्रप्रस्थ प्रयाणार्थ महत्संभार संभृतिः जरासंधवधव्याज मोचिताशेष भूमिपः सन्मार्गबोधको यज्ञ क्षितिवारण तत्परः शिशुपाल हतिव्याज जयशाप विमोचकः दुर्योधनाभिमानाब्धि शोषबाणवृकोदरः महादेव वर प्राप्त पुरशाल्व विनाशकः दंतवक्त्रवधव्याज विजयाघौघनाशकः विदूरथ प्राणहर्ता न्यस्तशस्त्रास्त्र विग्रहः उपधर्म विलिप्तांग सूतघाती वरप्रदः बलवल प्राणहरण पालितर्षि श्रुतिक्रियः सर्वतीर्थाघनाशार्थ तीर्थयात्रा विशारदः ज्ञान क्रिया विभेदेष्ट फल साधन तत्परः सारथ्याधिक्रियाकर्ता भक्त्यवश्यत्वबोधकः सुदामारंक भार्यार्थ भूम्यानीतेन्द्र वैभवः रविग्रह निमित्ताप्त कुरुक्षेत्रैक पावनः नृपगोपी समस्त स्त्री पावनार्थाखिल क्रियः ऋषिमार्ग प्रतिष्ठाता वसुदेव मखक्रियः वसुदेव ज्ञानदाता देवकी पुत्रदायकः अर्जुन स्त्री प्रदाता च बहुलाश्वस्वरूपदः श्रुतदेवेष्टदाता च सर्वश्रुति निरूपितः महादेवाद्यतिश्रेष्ठो भक्तिलक्षण निर्णयः वृकग्रस्त शिवत्राता नानावाक्य विशारदः नरगर्व विनाशार्थ हृत ब्राह्मण बालकः लोकालोक परस्थान
स्थित बालकदायकः द्वारकास्थ महाभोग नाना स्त्रीरतिवर्धनः मनस्तिरोधानकृत व्यग्रस्त्री चित्तभावितः मुक्तिलीला विहरणो मौशलव्याज संहृतिः श्रीभागवत धर्मादि बोधको भक्तिनीतिकृत उद्धव ज्ञानदाता च पंचविंशतिधा गुरुः आचार भक्ति मुक्त्यादि वक्ता शब्दोद्भव स्थितिः हंसो धर्म प्रवक्ता च शनकाद्युपदेशकृत भक्ति साधन वक्ता च योग सिद्धि प्रदायकः नाना विभूति वक्ता च शुद्ध धर्मावबोधकः मार्गत्रय विभेदात्मा नाना शंका निवारकः भिक्षु गीता प्रवक्ता च शुद्ध सांख्य प्रवर्तकः मनोगुण विशेषात्मा व्यापकोक्त पुरूरवाः पूजा विधि प्रवक्ता च सर्वसिद्धांत बोधकः लघुस्वमार्ग वक्ता च स्वस्थान गति बोधकः यादवांगोपसंहर्ता सर्वाश्चर्य गतिक्रियः कालधर्म विभेदार्थ वर्णनाशन तत्परः बुद्धो गुप्तार्थ वक्ता च नाना शास्त्र विधायकः नष्ट धर्म मनुष्यादि लक्षण ज्ञापनोत्सुकः आश्रयैक गति ज्ञाता कल्किः कलिमलापः शास्त्र वैराग्य संबोधो नाना प्रलय बोधकः विशेषतः शुकव्याज परीक्षित ज्ञान बोधकः शुकेष्ट गति रूपात्मा परीक्षित देह मोक्षदः शब्द रूपो नाद रूपो वेद रूपो विभेदनः व्यासः शाखा प्रवक्ता च पुराणार्थ प्रवर्तकः मार्कंडेय प्रसन्नात्मा वटपत्र पुटेशयः माया व्याप्त महामोह दुःख शांति प्रवर्तकः महादेव स्वरूपश्च भक्तिदाता कृपानिधिः आदित्यांतर्गतः कालः द्वादशात्मासु पूजितः श्रीभागवत रूपश्च सर्वार्थ फलदायकः इतीदं कीर्तनीयस्य हरिर्नाम सहस्रकं पंचसप्तति विस्तीर्णं पुराणान्तर्भाषितं य एतत् प्रातरुत्थाय श्रद्धावान् सुसमाहितः जपेदर्थाहितमतिः स गोविन्दपदं लभेत् सर्वधर्म विनिर्मुक्तः सर्वसाधनवर्जितः एतद्धारणमात्रेण कृष्णस्य पदवीं व्रजेत् हर्यावेशितचित्तेन श्रीभागवत सागरात् समुद्धृतानि नामानि चिन्तामणिनिभानिः कंठस्थितान्यर्थदीप्त्या बाधन्ते ज्ञानजं तमः भक्तिं श्रीकृष्णदेवस्य साधयन्ति विनिश्चितं किं बहुक्तेन भगवान् नामभिः स्तुत षड्गुणः आत्मभावं नयत्याशु भक्तिं च कुरुते दृढां यः कृष्णभक्तिमिह वाञ्छति साधनोघैर् नामानि भासुरयशांसि जपेत् स नित्यं तं वै हरिः स्वपुरुषं कुरुतेति शीघ्रम् आत्मार्पणं समधिगच्छति भावतुष्टः श्रीकृष्ण कृष्ण सख वृष्ण वृषावनिधृक् राजन्यवंशदहनान्नपवर्गवीर्य गोविन्द गोपवनिता व्रजभृत्य गीत तीर्थस्रवः श्रवणमङ्गल पाहि भृत्यान् श्री पुरुषोत्तम सहस्रनाम संपूर्णं श्री पुरुषोत्तम देवार्पणमस्तु।